ताई जगन्माते जगन्ज्योति लक्ष्मी नारायण सूर्य देवाय जगन्देवाय वायुपुत्र महाकालेश्वर बालाजी परमेश्वर गणेश देवताय ताई जगन्माते जगन्ज्योति लक्ष्मी नारायण सूर्य देवाय भद्रकाली पंडरी अनंतरूपिणी त्रिकाल भैरवी पद्मावती महाकाली यद्भवं तद्भवति महाकाली ईश्वर पार्वती परमेश्वरी ओम राम ह्रीं क्लीं ऐं ग्रीं स्वाहा। शांताय दिव्याय सत्यधर्म स्वरूपिणी स्वानंदाय तृप्ताय श्रीधराय नमो नमः। अखिलांडेश्वरी ब्रह्मांडम लोकेश्वरी नारायणी श्रीहरि महाकाली ओम राम विजयकाली जयकाली आदिशक्ति पराशक्ति इच्छाक्रिय ज्ञानशक्ति महाशक्ति महाकाली ईश्वर भारत किन शिवाय ओम नमः शिवाय ओम नमः शिवाय। ओम शक्ति गणनाथ ओंकार शक्ति ओम शक्ति परब्रह्म आदिपराशक्ति ओम शक्ति रिंकार तावरे पुरदरसि ओम शक्ति।